दैवत विनायकादि पंचक सहित नवद्येभ्यः एक सघृत पायस एक सघृत समाक सूर्यादि पंचदेवता भ्यो नमः। 3 में लगाओ। इदम अनुलेपनम सूर्यादि पंचदेवता भ्यो नमः। फिर लिया इदम अनुलेपनम समर्पयामि। ओ फूल एतऽ राखू, अहिना जेना कहब। अक्षत लिअ। इदम अक्षतम 3 बेर। इदम अक्षतम समर्पयामि सूर्यादि पंचदेवताभ्यो नमः। इदम अक्षतम सूर्यादि पंचदेवताभ्यो नमः। इदम अक्षतम समर्पयामि। फूल लिअ। एतानि पुष्पाणि सूर्यादि पंचदेवताभ्यो नमः। राखू। इदम बिल्वपत्रम सूर्यादि पंचदेवताभ्यो नमः। इदम दुर्वादलं सूर्यादि भगवते श्री विष्णवे नमः। इदं सचन्दन बिल्वपत्रं भगवते श्री विष्णवे नमः। एतानि दुर्वादलानि भूर्भुवस्वः भगवते श्री विष्णवे नमः। दुर्वादल दऽ देलियै, जल लिअ। एतानि गन्धपुष्प धूपदीप ताम्बूल यथाभाग नानाविधि नैवेद्यानि भूर्भुवस्वः भगवते श्री विष्णवे नमः। इदम आचमनीयं भगवते श्री विष्णवे नमः। एगो फूल लग कल जोड़ू। शांताकारं शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगन सदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमल नयनं योगिभिर्ध्यान गम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं। भूर्भुवस्सुः भगवते श्री विष्णवे नमः। एतानि पाद्यादीन् एकोर्घः समर्पयामि। देलियै चानन लिअ। श्रीखंड चंदनम कहियो। श्रीखंड नहीं, चानन लगाओ ना, फूल में लगा। श्रीखंड चंदनम दिव्यम गंधाढ्यम सुमनोहरम विलेपनम सुरश्रेष्ठ प्रीत्यर्थम प्रति गृहीताम इदमनुलेपनम भगवते श्री विष्णवे नमः। लगाओ धरा धरा 3 बेर, एक बेर लिअ, 3 बेर लगाओ। इदमनु लेपनम भगवते श्री विष्णवे नमः। इदमनु लेपनम भगवते श्री विष्णवे नमः। ई सब ज्योति बढ़िया से लिअ। हाँ, वो नहीं फूल होते, वो फूल ही देंगे। एते हाँ जब तिला और ये एते जब तिला भूर्भुवस्सुः।